ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मतले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रभूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रभूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विशुद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। श्रीगणेशं ऋणं चिन्ति वरेण्यं हूं नमः पठ। इमं मन्त्रं पठेदन्ते दतश्च शशिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रवर्धनः सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुधसंख्याभिः पुरश्चरणमीरितः वक्षमावर्धनात् सम्यक् वाञ्छितं फलमाप्नुयात्। ಭೂತಪ್ರೇತಪಿಶಾಚಾನಾಂ ನಾಶನಂ ಸ್ಮೃತಿಮಾತ್ರತಃ. ಐಶ್ವರ್ಯ ಯೋಗವನ್ನು ಕೊಡುವ ಈ ಲಕ್ಷ್ಮೀ ಗಣಪತಿ ಸ್ತೋತ್ರವನ್ನು ನೀವೊಬ್ಬರೇ ಕೇಳಿದರೆ ಸಾಕ. ನಿಮಗೆ ಗೊತ್ತಿರುವ ಎಲ್ಲರಿಗೂ ಶೇರ್ ಮಾಡಿ, ಈ ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಮತ್ತೊಂದು ವಿಡಿಯೋದಲ್ಲಿ ಸಿಗೋಣ. ಜಯ ಜಯ ಶಂಕರ, ಹರ ಹರ ಶಂಕರ.